श्रीगुरुभ्यो नमः। हरिः ओम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे। वागीसाद्यासु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तं नमामि गजाननं। शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। गोष्पदीकृतवारासिं असकीकृतराक्षसं रामायण महामालां रत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम्। आमिषैकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम्। उल्लङ्घ्य सिन्धो सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव तदाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलं। वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वतलयो वायव्यादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं। माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं देवं नैव जाने न जाने। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्री सीतारामाभ्यां नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। तच्छ्रुत्वा लक्ष्मणेनोक्तं वाक्यं वाक्यविशारदः प्रत्युवाच महातेजा प्रहसन् राघवो वचः। एवमेव नरश्रेष्ठा यथा वदसि लक्ष्मण वृत्रघातुम् अशेषेण वाजिमेधफलं यचयतु। श्रूयते हि पुरा सौम्या कर्धमस्य प्रजापतेः पुत्रो बाह्लीश्वरः श्रीमान् इलो नाम महायशाः। स राजा पृथिवीं सर्वां वशे कृत्वा सुधार्मिकः राज्यं चैव नरव्याघ्र पुत्रवत् पर्यपालयत्। सुरैश्च परमोदारैः दैतेयैश्च महादनैः नागराक्षसगन्धर्वैः यक्षैश्च सुमहात्मभिः पूज्यते नित्यशः सौम्या भयार्तैरघुनन्दन। अबिभ्यंश्च त्रयो लोकाः सरोषस्य महात्मनः। स राजा तादृशो ह्यासीत् धर्मे वीर्ये च निष्ठितः बुद्ध्या च परमोदारो बाह्लीकेशो महायशाः। सप्रचक्रे महाबाहुः मृगायां रुचिरे वने चैत्रे मनोरमे मासि सभृत्य बलवाहनः। प्रजघ्ने च नृपोरण्ये मृगन् शतसहस्रशः अत्वैव तृप्तिर्नाभूच्च राज्ञस्तस्य महात्मनः। नानामृगानामयुतं वध्यमानं महात्मना यत्र जातो महासेनः तं देशम् उपचक्रमे। तस्मिन् प्रदेशे देवेशः शैलराजसुतां हरः रमयामास दुर्दर्शः सर्वैरनुचरैः सह कृत्वा स्त्रीरूपमात्मानम् उमेशो गोपतिध्वजः। देव्याः प्रियचिकीर्षुः सन् तस्मिन् पर्वतनिर्झरे हेतु तत्र वनोद्देशे सत्त्वा पुरुषवादिनः वृक्षाः पुरुषनामानः ते भवन् स्त्रीजनास्तदा यच्च किञ्चन तत्सर्वं नारी संज्ञं बभूवः। एतस्मिन्नन्तरे राजा शैलः कर्दमात्मजः निघ्नन् मृगसहस्राणि तं देशम् उपचक्रमे। स दृष्ट्वा स्त्रीकृतं सर्वं सव्यालमृगपक्षिकम् आत्मानं स्त्रीकृतं चैव सानुगं रघुनन्दन। तस्य दुःखं महच्चासीत् दृष्ट्वात्मानं तथागतम्। उमापतेश्च तत्कर्म ज्ञात्वा त्रासम् उपागमत्। ततो देवं महात्मानं शितिकण्ठं कपर्दिनं जगाम शरणं राजा
सभृत्य बलवाहनः ततः प्रहस्य वरदः सह देव्या महेश्वरः प्रजापतिसुतं वाक्यम् उवाच वरदः स्वयम् उत्तिष्ठोत्तिष्ठ राजर्षे कार्दमेय महाबलः पुरुषत्वं ऋते सौम्या वरं वरय सुव्रता ततः स राजा दुःखार्तः प्रत्याख्यातो महात्मना न च जग्राह स्त्रीभूतो वरमन्यं सुरोत्तमात् ततः शोकेन महता शैलराजसुता नृपः प्रणिपत्य ह्युमां देवीं सर्वेणैवान्तरात्मना ईशे वराणां वरदे लोकानामसि भामिनी अमोघदर्शने देवी भज सौम्येन चक्षुषा हृद्गतं तस्य राजर्षेः विज्ञाय हरसन्निधौ प्रत्युवाच शुभं वाक्यं देवी रुद्रस्य सम्मता अर्धस्य देवो वरदो वरार्धस्य तव ह्यवम् तस्मादर्धं गृहानत्वं स्त्रीपुंसोर्यावदिच्छसि तदुद्भुततरं श्रुत्वा देव्या वरमनुत्तमं सम्प्रहृष्टमना भूत्वा राजा वाक्यमदाब्रवीत् यदि देवी प्रसन्ना मे रूपेण प्रतिमा भुवि मासं स्त्रीत्वम् उपासित्वा मासं स्यां पुरुषः पुनः ईप्सितं तस्य विज्ञाय देवी सुरुचिरानना प्रत्युवाच सुतं शुभं वाक्यम् एवमेव भविष्यति राजन् पुरुषभूतस्त्वं स्त्रीभावं न स्मरिष्यसि स्त्रीभूतश्च वरं मासं न स्मरिष्यति पौरुषम् एवं स राजा पुरुषो मासं भूत्वा धकां दमिः त्रैलोक्यसुन्दरी नारी मासमेकं यला भवतु इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 87तमः सर्गः। तां कथाम् ऐलसम्बन्धां रामेण समुदीरितां लक्ष्मणो भरतश्चैव श्रुत्वा परमविस्मितौ तौ रामं प्राञ्जलीभूत्वा तस्य राज्ञो महात्मनः विस्तरं तस्य भावस्य तदा प्रपृच्छतु पुनः कथं स राजा स्त्रीभूतो वर्तायामास दुर्गतिः पुरुषः स यदा भूतः कां वृत्तिं वर्तयत्यसौ भूयोस्तदाशितं तयोस्तद्भाषितं श्रुत्वा कौतूहलसमन्वितं कथयामास काकुत्स्थः तस्य राज्ञो यथागतं तामेव प्रथमं मासं स्त्रीभूता लोकसुन्दरी ताभिः परिवृता स्त्रीभिः ये च पूर्वं पदानुगाः तत्काननं विगाह्यासु विजह्रे लोकसुन्दरी द्रुमगुल्मलताकीर्णं पद्भ्यां पद्मदलेक्षणा वाहनानि च सर्वाणि सा त्यक्ता वै समं ततः सर्वथा भोगविवरे तस्मिन् रेमे इला तथा अथ तस्मिन् वनोद्देशे पर्वतस्य विदूरतः सरः सुरुचिरप्रख्यं नानापक्षिगणैर्युतं ददर्श सा इला तस्मिन् बुधं सोमसुतं ततः ज्वलन्तं स्वेन वपुषा पूर्णसोमविनोदितं तपं च तपस्त्रीप्रम् अम्बो मध्ये दुरासदं यशस्करं कामकरं तारुण्ये पर्यवस्थितं सातं जलाशयं सर्वं क्षोभयामास विस्मिता सहगैः पूर्वपुरुषैः स्त्रीभूतैरघुनन्दना बुधस्तु तां समीक्षैव कामबाणवशङ्गतः नोपलेभे तदात्मानं सञ्चचाल तदाम्भसि इलां निरीक्षमाणस्तु त्रैलोक्याभ्यधिकां शुभां चिन्तां सम्यभ्यतिक्रामत् कान्वियं देवताधिका न देवीषु न वा नागीषु नासुरीष्वप्सरुषु च दृष्टपूर्वा मया काचित् रूपेण अनेन शोभिता सदृशीयं मम भवेत् यदि नान्यपरिग्रहः इति बुद्धिं समास्थाय जलात् कूलम् उपागमत् आश्रमं समुपागम्य ततस्ताः प्रमदोत्तमाः शब्दापयतद्धर्मात्मा ताश्चैनं च ववन्दिरे सताः प्रपच्च धर्मात्मा कस्यैषा लोकसुन्दरी किमर्थम् आगता चैव सर्वामाख्यातचाविरम् शुभं तु तस्य तद्वाक्यं मधुरं मधुराक्षरं श्रुत्वा स्त्रियश्च ताः सर्वा ऊचुर्मधुरया गिरा अस्माकमेषा शुश्रोणी प्रभुत्वे वर्तते सदा अपतिः काननान्तेषु सहास्माभिश्चर्यतः सजौ तद्वाक्यमव्यक्तपदं तां सां स्त्रीणां निशम्य च
विद्याम् आवर्तनीं पुण्याम् आवर्तयत सद्विजः सोऽर्धं विदित्वा सकलं तस्य राज्ञो यथागतं सर्वा एव स्त्रियस्ताश्च बभाषे मुनिपुङ्गवः अत्र किं पुरुषी भूत्वा शैलरोदसी वत्स्यथा आवासस्तु गिरावस्मिन्न शीघ्रमेव विधीयताम् मूलपत्रफलैः सर्वा वर्तयिष्यथ नित्यदा स्त्रियः किं पुरुषान्नाम भर्तॄन् समलप्स्यथ तां श्रुत्वा सोमपुत्रस्य वाचं किं पूरुषीकृताः उपासां चक्रिरे शैलं वध्वस्ता बहुलास्तदा इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 88तमः सर्गः। श्रुत्वा किं पुरुषोत्पत्तिं लक्ष्मणो भरतस्तदा आश्चर्यमिति चाब्रूयात् उभौ रामं जनेश्वरम् अध रामः कथामेतां भूय एव महायशाः कथयामास धर्मात्मा प्रजापतिसुतस्य वै सर्वास्ता विधृता धृत्वा किन्नरी ऋषिसत्तमः उवाच रूपसम्पन्नां तां स्त्रियं प्रहसन्निव सोमस्याहं सुतयितः सुतः सुचिरिरानने भजस्व मां वरारोहे भक्त्या स्निग्धेन चक्षुषा तस्य तद्वचनं श्रुत्वा शून्ये स्वजनवर्जिता इला सुरुचिरप्रख्यं प्रत्युवाच महाग्रहम् अहं कामचरी सौम्या तवास्मि शतवर्तिनी प्रसाधि मां सोमसुता यथेच्छसि तथा कुरु तस्यास्तदद्भुतप्रख्यं श्रुत्वा हर्षमुपागतः सवीकामी सह तया रेमे चन्द्रमनःसुतः बुधस्य माधवो मासः ताम् इलां रुचिनाननाम् गतो रमयतोऽत्यर्थं क्षणवत् कस्य कामिनः अधमासेतु सम्पूर्णे पूर्णेन्दुसदृशाननः प्रजापतिश्रुतः श्रीमान् सजने प्रत्यबुध्यत सोपश्यन्न सोमजं तत्र तपन्तं सलिलाशये ऊर्ध्वबाहुं निरालम्बं तं राजा प्रत्यभाषत भगवन् पर्वतं दुर्गं प्रविष्टोऽस्मि सहानुगः न तु पश्यामि तत्सैन्यं क्व नु ते मामकागताः तच्छ्रुत्वा तस्य राजर्षेः नष्टसंज्ञस्य भाषितं प्रत्युवाच सुतं वाक्यं सान्त्वयन् परया गिरा अस्मवर्षेण महता भृत्यास्ते विनिपातिताः त्वं चाश्रम पदे सुप्तो वातवर्षभयार्दितः समास्वसि भद्रन्ते निर्भयो विगतज्वरः फलमूलासनो वीर निवसेह यथा सुखम् स राजा तेन वाक्येन प्रत्यास्वस्तो महामतिः प्रत्युवाच सतो वाक्यं दीनो भृत्यक्षयाद्भृशम् त्यक्ष्याम्यहं स्वकं राज्यं नाहं भृत्यैर्विना कृतः वर्तयेयं क्षणं ब्रह्मण्ण समनुज्ञातुमर्हसि सुतो धर्मपरो ब्रह्मन् ज्येष्ठो मम महायशाः शशबिन्दुरिति ख्यातः समे राज्यं प्रपत्स्यते न हि सक्ष्याम्यहं हित्वा भृत्यदारान् सुखान्वितान् प्रतिवक्तुं महातेजः किञ्चिदप्यशुभं वचः तथा ब्रुवति राजेन्द्रे मृतः परममद्भुतं सान्त्वपूर्वमधोवाच वासस्तैह रोचताम् न सन्तापस्त्वया कार्यः कार्दमेयमहाबलः संवत्सरोषितस्येह कारयिष्यामि ते हितं तस्य तद्वचनं श्रुत्वा बुधस्य क्लिष्टकर्मणः वासाय विदधे बुद्धिं यदुक्तं ब्रह्मवादिना मासं सस्त्री यथा तथा भूत्वा रमयत्यनिशं शुभा मासं पुरुषभावेन धर्मबुद्धिं जकारसः ततत्सा नवमे मासि इला सोमसुतात्सुतं जनयामास शुश्रोणी पुरूरवसमूर्जितं जातमात्रं तु शुश्रोणी पितृहस्तेऽन्यवेशयत् बुधस्य समवर्णाभं इलापुत्रं महाबलं बुधस्तु पुरुषीभूतं स वै संवत्सरान्तरं कथाभिरमयामास धर्मयुक्ताभिरात्मवान् इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 89तमः सर्गः। तथोक्तवति रामे तु तस्य जन्म तदद्भुतम् उवाच लक्ष्मणो भूयो भरतश्च महायशाः इलासा सोमपुत्रस्य संवत्सरमथोषिता अकरोत् किं नरश्रेष्ठ तत्सं
संसितुमर्हसि तयोस्तद्वाक्यमाधुर्यं निशम्य परिपृच्छतोः रामः पुनर्वाचे मां प्रजापतिसुते कथां पुरुषत्वं गते शूरे बुधः परमबुद्धिमान् संवर्तं परमोदारम् आजुहाव महायशाः शवनं भृगुपुत्रं च मुनिं च अरिष्टनेमिनं प्रमोदनं मोदकरं तथा दुर्वासनं मुनिम् एतान् सर्वान् समानीय व्याख्यज्ञस्तत्त्वदर्शितः उवाच सर्वान् सुहृदो धैर्येण सुसमाहितान् अयं राजा महाबाहुः कर्दमस्य जलस्सुतः जानीतैवं यथा भूतं श्रेयो ह्यस्य विधीयतां तेषां संवदतामेव तमाश्रममुपागमत् कर्दमस्तु महातेजा द्विजैः सह महात्मभिः पुलस्त्यश्च क्रतुश्चैव वषट्कारस्तथैव स ओंकारश्च महातेजः समाश्रयमुपागमत् ते सर्वे हृष्टमनसः परस्परसमागमे हितैषिणो बाह्लिपते पृथग्वाक्यान्यथा ब्रुवन् कर्दमस्त्वब्रवीद्वाक्यं सुतार्थं परमं हितं द्विजा शृणुतमद्वाक्यम् इच्छ्रेयः पार्थिवस्य हि नान्यं पश्यामि भैषद्यम् अन्तरा वृषभध्वजं नाश्वमेधात्परो यज्ञः प्रियश्चैव महात्मनः तस्माद्यजामहे सर्वे पार्थिवार्धे दुरासदम् कर्दमेनैव मुक्तास्तु सर्व एव द्रुजर्षभाः रोचयन्ति स्म तं यज्ञं रुद्रस्य आराधनं प्रति संवर्तस्य दुरादर्शेः शिष्यः परपुरञ्जयः मरुत्त इति विख्यातः तं यज्ञं समुपाहरत् ततो यज्ञो महान् आसीत् बुधाश्रमसमीपतः रुद्रश्च परमं दोषं जगामसु महायशाः अथ यज्ञे समाप्ते तु प्रीतः परमया मुदा उमापतिर्द्विजान् सर्वान् उवाच इलसन्निधौ प्रीतोऽस्मि अयमेधेन भक्त्या च द्विजसत्तमाः अस्य बाह्लीपतेश्चैव किं करोमि प्रियं शुभं तथा वदति देवेशे द्विजास्ते सुसमाहिताः प्रसादयन्ति देवेशं यथात् स्यात् पुरुषस्त्विला ततः प्रीतो महादेवः पुरुषत्वं ददौ पुनः इलायै स महातेजा दत्त्वा चान्तरधीयता विवृत्ते हयमेधेतु गतश्चादर्शनं हरः यथा गतं द्विजाः सर्वे ह्यगच्छन् दीर्घदर्शिनः राजा तु बाह्लिमुत्सृज्य मध्यदेशे ह्यनुत्तमं निवेशयामासपुरं प्रतिष्ठानं यशस्करं शशबिन्दुस्तु राजर्षिः बाह्लीं पुरञ्जयः प्रतिष्ठाने इलो राजा प्रजापतिसुतो बली सकाले प्राप्तवान् लोकम् इलो ब्राह्मम् अनुत्तमं बलः पुरूरवा राजा प्रतिष्ठानम् अवाप्तवान् ईदृशो ह्यश्वमेधस्य प्रभावः पुरुषर्षभौ स्त्रीभूतः पौरुषं लेभे यच्चान्यदपि दुर्लभम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 90तमः सर्गः एतत्फलं रामचन्द्रार्पणमस्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदां शतं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः मङ्गलं कौसलेन्द्राय महनीय गुणाब्दये चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिभागाय भव्यरूपाय मङ्गलं पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलं त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोदाराय मङ्गलं सौमित्रिणा च जानक्या चापबाणासिधारिणे संसेव्या सदा भक्त्या स्वामिने मम मङ्गलं दण्डकारण्यवासाय खण्डितामरशत्रवे गृत्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलं सादरं सपरीदत्तफलमूलाभिलाषिणे सौलभ्यपरिपूर्णाय सत्त्वोद्रिक्ताय मङ्गलं
హనుమత్సమవేతాయ హరీసాభీష్టదాయినే వాలిప్రమదనాయాస్తు మహాధీరాయ మంగళం శ్రీమతే రఘువీరాయ సేతుల్లంఘిత సింధవే ధృతరాక్షసరాజాయ రణధీరాయ మంగళం ఆసాద్య నగరీం దివ్యామభిషిక్తాయ సీతయా రాజాదిరాజరాజాయ రామభద్రాయ మంగళం మంగళాశాసనపరైః మదాచార్య పురోగమైః సర్వైశ్చ పూర్వైరాచార్యైః సత్కృతాయాస్తు మంగళం కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యద్యత్ సకలం పరస్మై నారాయణాయేతి సమర్పయామి యదక్షరపదభ్రష్టం మాత్రాహీనం చ యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవ శ్రీరాఘవనమోऽस्तुते ఆత్మాత్మం క్షితిజామతిః ప్రాణాః శరీరం గృహం పూజాతే విషయోపభోగరచనా నిద్రాసమాధిస్థితిః సంచారపదయో ప్రదక్షిణవిధి స్తోత్రాన్ని సర్వా గిరో యద్యత్ కర్మ కరోమి తత్తదఖిలం రామాస్తు తే పూజనం ఏతత్ఫలం రామచంద్రార్పణమస్తు.